नमाम्यहम् ओम नमो ब्रह्मादिभ्यो ब्रह्मविद्याय संप्रदायकर्तृभ्यो वंशऋषेभ्यो नमो गुरुभ्यः सर्वोपप्लवरहितज्ञानप्रत्यगद्धो ब्रह्मैवाहमस्मि सोऽहमस्मि ब्रह्माहमस्मि नारायणं पद्मभूषणं व्यासं गोविन्द्रयोगीन्द्रपदाशिष्यं श्री शंकराचार्यवास्य पद्मफलमञ्चस्तमगणं शिष्यं तत्रोटकपातिकारण्या अस्मद्गुरोस्तमानतोऽस्मे गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्रीनाथादि गुरुत्रयं गणपतिपीठत्रयं भैरवं सिद्धो गौडत्रयं वदेवो धूतीकरमण्डलं वीराज्वश्रीकृष्णमकं वीरावलीपद्धकं श्रीमन्नारायणमन्त्रराजसहितं वन्दे गुरोर्मण्डलं सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीगुरुः सर्वकारणभूतासिद्धिः ॐ यस्यगुणामरूपाभ्यां या देवी सर्वमङ्गलां तयोस्मत् पुंसां सर्वधैर्यमङ्गलं नामस्तेषां जयस्तेषां वरस्तेषां पराभवः येषां देवरस्तो हृदयस्तो जनार्दनः आवदामभक्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीलक्ष्मीनारायणाभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः अरुन्धतीवासिष्ठाभ्यां नमः उमामहेश्वराभ्यां नमः ओम श्री सीतारामाभ्यो नमः महादेवेभ्यो नमः पूजा सामग्री में उत्तम दीप जलाते हैं ओम